हरि ओम। देहि सौभाग्यमारोग्यम देहि मे परमं सुखम रूपम देहि जयम देहि यशो देहि दुसो जहि। उपस्थिताः समेपि श्रोतारः आचार्याः अथ च गणस्य संचालकाः संयोजकाः परामर्शकाः इति। अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः समुपस्थितोऽस्मि। अद्य 48 संख्यात्मिका या कारिका विद्यते, तस्याः कारिकायाः तदग्रिमा च या कारिका विद्यते, तस्याश्च व्याख्यानं कर्तव्यमस्ति। तत्र इतः पूर्वम् इदं प्रतिपादितं यद् समेषां ध्वनीनां स्फोटप्रकाशकत्वे उपयोगः विद्यते। न हि एकः अपि ध्वनिः निरर्थकः अस्ति, एकोऽपि ध्वनिः निरर्थकत्वं न भजति। आदितः आरभ्य अन्तं यावन्तः अपि वर्णध्वनयः सन्ति, तेषां समेषां ध्वनीनां स्फोटप्रकाशकत्वे स्फोटप्रकाशके उपयोगः विद्यते इति व्यवस्थापितम् इतः पूर्वम्। अद्य प्रत्येकः या प्रत्येकोऽपि ध्वनिः उपायभूतः एव विद्यते स्फोटप्रकाशके इत्येव प्रतिपादयितुम् इदं पद्यं लिखति आचार्यः। प्रत्येकमपि ध्वनिः स्फोटप्रकाशे उपायभूतः एव वर्तते, न तु नैरर्थकत्वं भजति। इदमेव प्रतिपादयितुम् आचार्यः कथयति यत् प्रत्ययैः अनुपाख्यैः ग्रहणानुगुणैस्तथा ध्वनिप्रकाशिते शब्दे स्वरूपम् अवधार्यते। अन्वयः विद्यते अस्याः कारिकायाः यद् तथा ग्रहणानुगुणैः अनुपाख्यैः प्रत्ययैः ध्वनिप्रकाशिते शब्दे स्वरूपम् अवधार्यते। तथा अर्थात् तेन प्रकारेण। तथा केन प्रकारेण? तै अनुवाकवत् श्लोकवद् वा। यथा पूर्वस्मिन् पद्ये कथितमासीत् यद् चरणचतुष्टयात्मकः छन्दोबद्धः यः पदसमुदायः तस्य समुदायस्य नानात्वेपि वाक्यपदानां संकलनया समूहालंबन एक स्मृति बुद्धि विषयत्वेन एकत्वोपदेशे उपगच्छति। तेनैव प्रकारेण ग्रहण अनुगुणैः ग्रहणपदे नत्र व्यक्तः, तो व्यक्तस्फोट स्वरूप ज्ञानोपायैः ग्रहण अनुगुणैः इत्यस्य अर्थः व्यक्तस्फोट स्वरूप ज्ञानोपायैः, अर्थात स्फोटस्य स्वरूपः यः व्यक्तः तद् व्यक्तस्फोटस्वरूप ज्ञानस्य उपायभूतः विद्यते ध्वनिः। उपायभूताः विद्यन्ते सर्वे ध्वनयः इति। एवमेव अनुपाख्यैः अवाच्यैः किन्तु प्रत्ययैः अर्थात् मध्यवर्तिभिः
वर्ण पद अवांतर ज्ञानैः। प्रत्ययो नाम ज्ञानम, तो मध्यवर्तिभिः वर्णपद अवांतर ज्ञानैः। तात्पर्यमिदं वर्तते यद् यथा घट शब्दः अस्ति, घटः इति शब्दे चत्वारः ध्वनयः, घकारः अकारः टकारः अकारः। तत्र न हि कस्यचित् एकेनैव ध्वनिना व्यक्तस्य एकेनैव ध्वनिना व्यक्तः भवति शब्दः। स्फोटाख्यः शब्दः एकेनैव ध्वनिना व्यक्तः न भवति, किन्तु समेषां ध्वनीनां स्फोटस्य व्यक्ते उपयोगः विद्यते। तदेव कथयति मध्यवर्तिभिः। एकस्मिन् पदे आदितः आरभ्य अन्तं यावत् मध्ये यावन्तः अपि ध्वनयः सन्ति, तेषां समेषां ध्वनीनां यद् ज्ञानं तद् ज्ञानस्य उपयोगः विद्यते। ध्वनि प्रकाशिते अर्थात आदितः चरम पर्यन्तं समुदितेन, प्रथमतः आरभ्य अन्तिमं यावत् समुदितेन ध्वनिना अभिव्यक्ते शब्दे उपेये वाचके शब्दे स्वरूपम अर्थात स्फोटस्य पूर्ण रूपम स्वरूपम अवधार्यते, स्फुटं गृह्यते। अर्थात प्रारंभतः आरभ्य अंतिमं यावत् कस्मिंश्चिदपि शब्दे ये ध्वनयः सन्ति तेषां समेषां ध्वनीनाम् उपयोगः भवति। न हि मात्र एकेनैव ध्वनिना शब्दस्य व्यक्तस्वरूपस्य ज्ञानं भवति। यथा अनुवाके अनेके मंत्राः भवन्ति, तत्र एक मंत्रेण अनुवाक संज्ञा न भवति, किन्तु तत्र पठिताः एपि मंत्राः तेषां समेषां मंत्राणां समुदायः एव अनुवाकः। श्लोके चरणचतुष्टयात्मक श्लोकः चरणचतुष्टयात्मकः भवति। चरणचतुष्टयात्मकः यः श्लोकः, तस्मिन् श्लोके चरणचतुष्टयात्मके एकेन चरणेन श्लोक संज्ञा न भवति। एकस्य चरणस्य छन्दोबद्ध सत्वे या एकस्य चरणस्य छन्दोबद्धता सत्वे सः श्लोक पदवाच्यः न भवति, किन्तु चरण चतुष्टयात्मकः यः छन्दोबद्धः पद समुदायः सः एव श्लोक संज्ञकः। तस्यैव श्लोकत्वेन व्यवहारः इति, न हि एकेन छन्दोबद्धेन पदसमुदायेन तस्य श्लोक संज्ञा भवितुमर्हति। तद्वदेव विद्यते यद् कस्मिंश्चिदपि शब्दे या कश्चनपि शब्दः स्वस्वरूपम् अवधार्यते, तस्मिन् स्वरूपावधारणे समेषां ध्वनीनाम् उपयोगः विद्यते। यथा घट शब्दः अथवा आदितः अन्तं यावत्, यथा अनुवाक विषये अहम् उक्तवान् अस्मि, यदि प्रत्येकाणां मन्त्राणां ज्ञानद्वारेणैव अनुवाकस्य पूर्णरूपस्य या अनुवाकस्य पूर्णरूपता भवति, अथवा प्रत्येक चरणवर्ति सकल पद ज्ञानद्वारेणैव श्लोकस्य संपूर्णता भवति।
एकेन चरणेन छंदोबद्ध समुदायेन पद समुदायेन सह श्लोकः न भवति। एकस्य मंत्रस्य कृते अनुवाकत्व व्यवहारः न भवति। मंत्र समुदायानां कृते एव अनुवाकत्व व्यवहारः चरण चतुष्टयात्मक छंदोबद्ध पद समुदायस्य कृते एव श्लोकत्व व्यवहारः। एतेन किम् आगच्छति यद् श्लोकस्य व्यक्तरूपस्य ज्ञानं कदा भवति। न हि समेषां छंदोबद्ध पद समुदायानां श्लोक संज्ञा भवति। कः छंदोबद्ध पद समुदायः श्लोक पदवाच्यः तो सः एव छंदोबद्ध समुदायः श्लोक पदवाच्यः यत्र यः चरण चतुष्टयात्मकः। तत्र प्रत्येकस्य चरणस्य उपयोगः विद्यते श्लोकस्य स्फुटज्ञानाय। संपूर्ण निखिल चरण चतुष्टयात्मकस्य उपयोगः विद्यते श्लोक व्यवहाराय। अन्यथा तेषु चरणेषु यदि एकमपि चरणं न स्यात् तदा तादृशस्य छंदोबद्ध पद समुदायस्य श्लोक संज्ञा न भवति, न भविष्यति, न वा वक्तुं शक्नुमः। एवं सति विचारणीयः विषयः अयं वर्तते यदि यथा वेदे यः अनुवाकः पठितः वर्तते यस्य अध्याय विशेषस्य कृते अनुवाक इति शब्दव्यवहारः तस्मिन् अनुवाके येषां मंत्राणां परिगणनमस्ति तत्र निखिलान् मंत्रान् आदाय एव तदध्याय विशेषस्य कृते अनुवाक संज्ञा भवति। एकस्य मंत्रस्य कृते या एकं मंत्रम् आदाय तदध्याय विशेषस्य अनुवाक संज्ञा न भवति। अतः अनुवाकस्य परिपूर्तये यथा समेषां तदध्याय पठितानां मंत्राणाम् उपयोगः एवमेव श्लोक परिपूर्तये यथा समेषां छंदोबद्ध पद समुदाय चरण चतुष्टयात्मकानाम् उपयोगः प्रत्येकस्य चरणस्य उपयोगः एकस्यापि चरणस्य अभावे तादृश छंदोबद्ध पद समुदायस्य कृते श्लोकत्वेन व्यवहारः न भविष्यति, न भवति वा। एवं रीत्या यथा श्लोकस्य स्फुट प्रतीतिः चरण चतुष्टयेन भवति, चरण चतुष्टयेन छंदोबद्ध पद समुदायेन भवति, तद्वदेव घटः इत्यत्रापि यद्यपि चत्वारः वर्णाः सन्ति तत्र न हि एकः वर्णः स्फुटस्य शब्दस्य ज्ञाने ज्ञापयितुं समर्थः। एकः वर्णः स्फुटस्य शब्दस्य स्फोटाख्यस्य शब्दस्य ज्ञापयितुं न समर्थः। किंतु यह वर्ण समुदायः विद्यते, वर्ण चतुष्टयात्मकस्य यः समुदायः सः समुदायः एव सम्यक् ज्ञापयितुं शक्यते या ज्ञापयितुं शक्यः वर्तते। सः समुदायः एव एकेन वर्णेन घटस्य ज्ञानं न भवति। यस्य पिंड विशेषस्य कृते लोके घटिति व्यवहारः तस्य पिंड विशेषस्य ज्ञानं मात्र घकारोच्चारणेन न भवति, मात्र टकारोच्चारणेन न भवति, न वा मात्र अकारोच्चारणेन। यदि पूर्वेनैव वर्णेन
तादृशस्य प्रतीतिः स्यात् तदा द्वितीयवर्णस्य वैयर्थ्यापत्तिः। यदि द्वितीयेनैव वर्णेन तादृशार्थ प्रतीतिः स्यात् तथा प्रथमवर्णस्य प्रथमोच्चारण उच्चरित वर्णस्य वैयर्थ्यापत्तिः। एवं रीत्या एकेन वर्णेन न हि स्फुटितस्य न हि सम्यक् शब्दस्य प्रतीतिः। यस्य अर्थस्य कृते सः शब्दः लोके प्रसिद्धः, किन्तु यावन्तः अपि वर्णाः सन्ति तेषां समेषां वर्णानां तस्मिन् ज्ञाने उपयोगः परस्पर साहाय्येनैव, वर्णानां परस्पर साहाय्येनैव अभिव्यक्तस्य घटस्य स्फुटस्य घटस्य स्फुटस्य स्फोटाख्यस्य शब्दस्य च प्रतीतिः भवति, ज्ञानं भवति। अतः समेषाम् उपयोगः। एवं सति मध्यपातिनः ये ध्वनयः सन्ति ते समेऽपि ध्वनयः शब्दज्ञानाय उपयोगिनः सन्ति। एकोऽपि ध्वनिः निरर्थकः नास्ति। तदेव कथितं ध्वनि प्रकाशिते शब्दे स्वरूपम् अवधार्यते। ध्वनि प्रकाशिते तत्र ध्वनिपदेन एकस्य वर्णस्य ग्रहणं न कर्तव्यं भवति, किन्तु आदितः अन्तं यावत् समेऽपि वर्णाः ध्वनिपदवाच्याः भवन्ति। अतः समेषां वर्णध्वनीनाम् उपयोगः भवति घटशब्दज्ञाने। तदेव कथ्यते ध्वनि प्रकाशिते शब्दे स्वरूपम् अवधार्यते। स्वरूपम् इत्यत्र स्फुटस्वरूपं, पूर्णस्वरूपं, पूर्णं स्वरूपं, स्फुटस्वरूपं। स्फुट अर्थात झटिति प्रतीयमानत्वं। स्फुटत्वं नाम भवति झटिति प्रतीयमानत्वं। तो स्फोटस्य पूर्णं स्वरूपं गृह्यते। कदा गृह्यते? ध्वनि प्रकाशिते। अर्थात समेऽपि वर्णाः वर्णात्मिकाः ये ध्वनयः ते समेऽपि ध्वनयः परस्परं सम्मिल्यैव सम्यक् शब्दस्य अवधारणं कारयन्ति इति। एकेन वर्णध्वनिना शब्दस्य स्पष्टतया स्फुटतया पूर्णस्वरूपेण तस्य ज्ञानं न भवति इति। अतः समेषां ध्वनीनाम् उपयोगः विद्यते सम्यक् स्वरूप सम्यक् स्फोटस्वरूप ज्ञानाय। इदमेव तात्पर्यं विद्यते अस्य पद्यस्य। सकृत दुर्ज्ञानेन स्फोटः सम्यक्तया न ज्ञायते, किन्तु सकलध्वनिभिः सम्यक् अभिव्यक्तस्य स्फोटस्य स्वरूपज्ञानं भवति। अतः मध्यपातिनां समेषां ध्वनीनाम् उपयोगः तादृशः एव विद्यते यादृशः उपयोगः अन्तिमो यो ध्वनिः तस्य ध्वनेः इति। अग्रिमं पद्यं विद्यते नादैराहितबीजायाम् अन्तेन ध्वनिना सह आवृत्तपरिपाकायां बुद्धौ शब्दः अवधार्यते। तात्पर्यमिदमस्ति यद् प्रत्येक ध्वनि संस्कार परिपाकबलेनैव प्रत्येक ध्वनि संस्कार परिपाकबलेनैव स्फोटस्य स्फुट प्रतिपत्तिः भवति, स्फुट ज्ञानं भवति। एक ध्वनि संस्कार बलेन स्फोटस्य स्फुट प्रतिपत्तिः न भवति। अतः समेषां
ध्वनीनाम् उपयोगः। अन्वयः विद्यते अस्य पद्यस्य कारिकायाः वा यद् नादैराहितबीजायाम् आवृत्तपरिपाकायां बुद्धौ अन्तेन ध्वनिना सह शब्दः अवधार्यते। नादैः नादपदवाच्यः कः भवति? नादः ध्वनिः। नाद विषये अस्ति विवादः अथवा अस्ति विचारः। अनाहत नाद सामान्यतः नादपदेन ध्वनेः ग्रहणं भवति, किन्तु तत्रैव कश्चित् भवति अनाहत नादः। अनाहत नादपदेन ब्रह्मणः एव ग्रहणं भवति। यस्यां बुद्धिगुहायां सः शब्दः तिष्ठति, सः शब्दः तस्यैव शब्दस्य अनाहत नादपदेन ग्रहणं भवति। किन्तु अत्र उक्तं नादैः। नादैः तत्र एकवचनस्य प्रयोगः न कृतः, किन्तु नादैः अर्थात् प्रत्येकध्वनिभिः आदितः अन्तं यावत् प्रत्येकध्वनिभिः। यथा घट शब्दः, घट शब्दे या राम शब्दः वर्णचतुष्टयात्मकस्य समुदायभूतः अयं राम शब्दः। तत्र आदितः रेफः विद्यते, अन्तिमः अकारः विद्यते। अतः रेफातारभ्य अकारं यावत् यः समुदायः वर्णसमुदायः तत्तद् वर्णस्वरूपाः ये ध्वनयः ते समेपि ध्वनयः प्रत्येकभिः ध्वनिभिः आहितबीजायाम्। आहितः सन्निवेशितः। आहितः अर्थात् सन्निवेशितः। किमर्थं? तो स्फोट स्वरूप प्रकाशन योग्य संस्कारायां न आहित बीजायां बीजम कारणम। तो आहित बीजायाम इत्यस्य तात्पर्यं यद् स्फोट स्वरूप प्रकाशन योग्यः यः संस्कारः तस्मिन् संस्कारे अथ च आवृत्त परिपाकायाम। आवृत्त परिपाका लिखितम् आवृत्त परिपाकायाम। पुनः पुनः भावना बलात् आवृत्त इत्यस्य कः अर्थः? पुनः पुनः अभ्यासः। आवृत्त शब्दस्य आवर्तनं पौनः पुण्येन कथनं यथा अस्माभिः अनुभूयते। यद् कश्चन वैदिकः गुरुः वेदमन्त्रान् पाठयति स्वशिष्यान्, तदा सः गुरुः यं मन्त्रम् उच्चारयति पुनः पुनः तं मन्त्रम् उच्चारयति। शिष्याः तं गुरुमुखात् तं मन्त्रं श्रुत्वा तादृशमेव पुनः पुनः उच्चारयन्ति। एतेन किं भवति? अभ्यासः भवति। एवमेव पुनः आवृत्त पुनः पुनः इति। पुनः पुनः भावना बलात्। भावना अत्र भावना बलात् इत्यस्य किंचित इति पदस्य किंचित रहस्यं विद्यते। योग सूत्रे एकं सूत्रमस्ति, तज्जपः तदर्थ भावनञ्च इति। तस्य वाचकः प्रणवः इति पूर्वं
तस्य वाचकः प्रणवः एतदनन्तरं सूत्रमस्ति तज्जपः तद्भावनञ्च। तज्जपः तद्भावनञ्च इत्यत्र तत्र यः भावना शब्दः आगतः, जपः तु यथावत् शब्दोच्चारणं, जपः भवति यथावत् शब्दोच्चारणं, किन्तु तद्भावनं किमस्ति, यद् ईश्वर विषयिणी बुद्धिः, ईश्वर विषयकं यद् ज्ञानं, या ईश्वर विषयिणी या बुद्धिः, सा बुद्धिः एव चेतसि तिष्ठेत। तदतिरिक्ता अन्या बुद्धिः अन्यद् ज्ञानं चेतसि न तिष्ठेत। यदा पुनः पुनः ईश्वर विषयिणी बुद्धिः, ईश्वर विषयकं चिन्तनम् अंतःकरणे भवति, चेतसि भवति, तदा अंतःकरण वृत्तयः ये अन्ये विषयाः ईश्वर विषयक चिन्तनातिरिक्ताः ये विषयाः, तेषां विषयानां निवृत्तिः भवति। तज्जपः पुनः पुनः यदा तस्य उच्चारणं क्रियते, पुनः पुनः ओम शब्दस्य यदा उच्चारणं क्रियते, यथावत् शब्दोच्चारणं जपः भवति। तो ईश्वर पदवाच्यः कः, ओम पदवाच्यः कः भवति, ईश्वरः ब्रह्म, तस्य वाचकः प्रणवः। तो तस्य वाचकः प्रणवः ओम इति। तत्र ओम इति शब्दस्य पुनः पुनः यदा जपः यथावत् उच्चारणं पुनः पुनः उच्चारणं क्रियते, तदा ओम शब्दस्यैव पुनः पुनः उच्चारणे तत्रैव मनः संलग्नो भवति। तदुच्चारणे संलग्नितं मनः यदा मनः संलग्नं भवति, तदा अन्ये ये विचाराः, तेषां विचाराणां निवृत्तिः भवति। पुनश्च तद्भावनम् अर्थात ईश्वर विषयकं ब्रह्म विषयकं यदा पुनः पुनः चिंतनं भवति, न हि एकदैव चिंतनेन विषयांतराणां लौकिक विषयाणां निवृत्तिः, किन्तु पुनः पुनः अंतःकरणे चेतसि चिंतनेन विद्यमानाः ये विषयाः ईश्वरचिन्तनातिरिक्ताः विषयाः, ईश्वरातिरिक्ताः विषयाः, ब्रह्मणः तिरिक्ताः विषयाः, तेषां विषयाणां निवृत्तिः भवति। यदा विषयांतराणां निवृत्तिः, तदा एकः एव ध्येयः अवशिष्टः भवति, स च भवति योगदृष्ट्या ईश्वरः इति। अंतःकरणे अन्यः कश्चन विषयः या अन्यस्य कस्यचित् विषयस्य वृत्तिता एव न भवति। अत्रापि तदेव उक्तं पुनः पुनः भावना बलात्, अर्थात पुनः पुनः वर्ण विषयकः ध्वनि विषयकः यः चेतसि विचारः चेतसि चिन्तनं विद्यते, तेन स्फोट स्वरूपः दृढ़तरः भवति। एवं सति अंतःकरणे चरमेण अंतेन ध्वनिना अर्थात चरमेण ध्वनिना सह कृतायां शब्दः पूर्णस्वरूपः व्यक्तः स्फोटः सम्यक् अवधार्यते निश्चीयते। न हि आद्येन केवलेन अर्थात प्रथम
न वा केवलेन अन्तेन ध्वनिना वा स्फोटः स्फुटं परिज्ञायते, किन्तु सर्वैः उत्तरोत्तरकर्षेण संस्काराधानेन चरम ध्वनि ग्रहण काले संकलय्य एक बुद्धि विषयैः पूर्ण स्फोट स्वरूपम व्यक्तं प्रकाश्यते। ते एतावता कस्यचन ध्वनेः अनर्थक्यं नास्तीति भर्तृहरेः हृदयम्। समेषां ध्वनीनां तद्वदेव सार्थक्यं यथा सार्थक्यं अन्त्यध्वनेः अन्त्यः यः ध्वनिः विद्यते तस्य ध्वनेः यथा सार्थक्यं तद्वदेव समेषां ध्वनीनां सार्थक्यम्। अतः एकः अपि ध्वनिः अनर्थकः नास्ति। समेषां ध्वनीनां सहयोगेनैव स्फोटस्य शब्दस्य अभिलषितस्य शब्दस्य सम्यक् स्वरूपस्य ज्ञानं भवति। एकेन ध्वनिना सम्यक् स्वरूपस्य ज्ञानं न भवितुमर्हति। अन्येपि दृष्टान्ताः भवन्ति यद् यथा कश्चन जनः संगीतशास्त्रं पठति, संगीतशास्त्रे निषाद, अर्षभ, गान्धारादि सप्तस्वराणां प्रसिद्धिः अस्ति, किन्तु तेषां सप्तस्वराणां साक्षात्कारः किम् एकदैव उच्चारणेन सकृदेव उच्चारणेन श्रवणेन वा कदापि भवितुं शक्नोति, कदापि भवति न भवति। किन्तु यः शिक्षां स्वीकरोति, यः अभ्यासं करोति, सः जनः पुनः पुनः श्रवणं करोति गुरुमुखात्, अथ च अभ्यासं करोति। न हि मात्र श्रवणेनापि तेषां स्वराणां सप्तस्वराणां साक्षात्कारः भवितुं शक्नोति। गुरुमुखात् सम्यक् एकाग्रचित्तेन गुरुमुखात् एकाग्रचित्तेन सम्यक् शृणोति। ध्यानलक्षणेन एकाग्रमनसा श्रवणं करोति। पुनश्च श्रवणानन्तरम् अभ्यासं करोति, पुनः पुनः अभ्यासं करोति, पुनः पुण्येन अभ्यासं करोति। तदा एव तस्य सप्तस्वराणां साक्षात्कारः भवति। पुनः पुनः अभ्यासेन किं भवति? यद् तस्य संस्काराः दृढीभूताः भवन्ति। दृढीभूतानां संस्काराणां कृते एव परिपक्वबुद्धिः इति व्यवहारः। यस्य कस्यापि विषयस्य जनाः ज्ञानं कर्तुम् इच्छन्ति, तद् विषयकाः संस्काराः यदा दृढीभूताः भवन्ति तदा जनाः कथयन्ति यत् एतेषाम् एतस्मिन् विषये बुद्धिः परिपक्वा जाता। तथैव स्फोटस्य साक्षात्कारः केवलेन एकेन ध्वनिना सकृदेव ज्ञातेन श्रवणेन वा ध्वनेः ज्ञानं कथं भवति? श्रोत्रेन्द्रियेण तस्य श्रवणं भवति। तो सकृदेव ज्ञातेन अर्थात् श्रवणेन न भवति। किन्तु आदितः अन्तं यावत् अर्थात प्रथम ध्वनितः आरभ्य अंतिमं ध्वनिं यावत् सर्वैरेव उत्तरोत्तरं संस्कारोत्कर्षेण यदा सः पुनः पुनः अभ्यासं करोति तदा संस्काराणाम् उत्कर्षः भवति। तो संस्कारोत्कर्षेण
स्फुट स्फुटतर स्फुटतम क्रमेण स्फोटस्य स्फोटम द्योतयन्ति ते ध्वनिनः इति। यतैः ध्वनिभिः स्फोटः स्फुट्यते न हि मात्र सकृदेव एकदा न हि मात्र एकदैव कस्यचित् वर्णध्वनेः श्रवणे शब्दस्य स्फुटस्वरूपस्य ज्ञानं भवति, किन्तु पुनः पुनः अभ्यासेनैव स्फोटस्य साक्षात्कारः भवति। ध्वनि विषयकः यः संस्कारः सः संस्कारः परिपक्वः भवति। संस्कार विषयिणी बुद्धि तस्य परिपक्वा भवति। एवं रीत्या सर्वेषां ध्वनीनां सार्थक्यं विद्यते न हि मात्र एकेनैव ध्वनिना स्फोटस्य स्वरूपस्य आन्तरशब्दस्य वा ज्ञानं भवितुमर्हति। ते पूर्वे ये ध्वनयः सन्ति स्वं स्वं रूपं स्फोटे रञ्जयन्तः अपि स्फुटं न प्रकाशयन्ति, किन्तु केवलं स्वसंस्कार बीजमेव आधत्ते संस्कारम् उत्पादयन्ति। ध्यानं दातव्यं यद् ध्वनिः शब्दं न व्यञ्जयति, किन्तु ध्वनिः संस्कार बीजं धारयति, संस्कार बीजं उत्पादयति। पूर्व ध्वन पूर्वे ध्वनयः सन्ति तेषां ध्वनीनां विषये इदं मतं। तेन संस्कारेण अन्तिमः यः ध्वनिः विद्यते तच्चरमेण ध्वनिना सह ते संबलिताः संस्काराः एक बुद्धि विषयाः सन्तः स्फोटं द्योतयन्ति। इयमेव शाब्दिकानां प्रक्रिया विद्यते। स्फोटस्वरूपस्य ज्ञानाय शाब्दिकानाम् इयमेव प्रक्रिया विद्यते। अद्य कारिकाद्वयस्य व्याख्यानं जातम्। एतद् पद्यद्वये कारिकाद्वये वा नाधिकं व्याख्यानमासीत्, किन्तु सारांशेन इदमेव वक्तुं शक्नुमः यद् एकस्मिन् शब्दे यावन्तः अपि वर्णध्वनयः सन्ति समेषां वर्णध्वनीनां तादृशः एव उपयोगः, यथा उपयोगः अन्त्यध्वनेः विद्यते। इदमेव प्रतिपादयितुम् इच्छति आचार्यः। अतः अयमेव विषयः प्रतिपादितः वर्तते। अद्य अहम् अत्रैव विरमामि। पुनः यथा समयम् अहम् उपस्थितो भविष्यामि। धन्यवादाः। अत्र फेस्बुक गणे अहं पश्यामि यद् केचन आचार्याः मुनयः च संयुक्ताः सन्ति, मां शृण्वन्ति। अहं भवतां समेषां हृदयेन स्वागतं करोमि, कार्तज्ञं बिभर्मि। नमो नमः। धन्यवादाः आचार्याः।